मानयो कोना कवि गेलौं, कोना कवि गेलौं, भगवान। देहि परत्र व परानिमित्तम् एतां नानाविध नैवेद्यान् ओम त्वदीयं वस्तु गोविन्दं शुभमेव समर्पितं गृहां सुमुखो भुक्त्वा प्रसीद। पुरुषोत्तम इदं नैवेद्यं भगवान श्री सत्यनारायणाय नमः। जल दियौ हुनका भगवान और एना के शेष कने अर्पण करियौ। ओकरा दुनू हाथ ओला दुनू हाथ अर्पण करियौ। नारायण नमः। धूप देवानां धूपोयं प्रतिगृहीतं एक धूपा भगवान श्री सत्यनारायणाय नमः।